श्री सरस्वती स्तोत्रम्। ओम सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात्। नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्या संपत्ति देवाणी सरस्वती नमोस्तुते। ऐं बीजपूजिते देवी वीणा संगीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोस्तुते। वागदेवीं स्वरमार्धुयां संगीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणा गानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं। वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणा सुस्वरसानन्दां वाणी वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्स्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं। स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीवाण्यै सुमङ्गलम्। ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात्। नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्या संपत्ति देवाणी सरस्वती नमोस्तुते। ऐं बीजपूजिते देवी वीणा संगीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोस्तुते। वागदेवीं स्वरमार्धुयां संगीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणा गानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं। वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणा सुस्वरसानन्दां वाणी वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापसाम्यां च
संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्सस्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्यै प्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीववाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमार्धुयां सङ्गीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्सस्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्यै प्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीववाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमार्धुयां सङ्गीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च
वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुत्सिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्स्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीववाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमार्धुयां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुत्सिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्स्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीववाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमार्धुयां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च
ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लये लास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्सस्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीवाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमार्धुयां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लये लास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्सस्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीवाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फुरते
सरस्वती नमोस्तुते वागदेवीं स्वरमार्धुयां संगीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्स्तां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीवाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोस्तुते वागदेवीं स्वरमार्धुयां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्स्तां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं
मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीववाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्या सम्पत्ति देवाणी सरस्वती नमोस्तुते ऐं बीजपूजिते देवी वीणा संगीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोस्तुते वाग्देवीं स्वरमार्धुयां संगीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्सस्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्युप्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीववाण्यै सुमङ्गलम् ॐ सरस्वत्यै च विद्महे वगार्थायै च धीमहि तन्नो वाणी प्रचोदयात् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्या सम्पत्ति देवाणी सरस्वती नमोस्तुते ऐं बीजपूजिते देवी वीणा संगीतमोदिते ज्ञानमोक्षकविस्फुरते सरस्वती नमोस्तुते वाग्देवीं स्वरमार्धुयां संगीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचां च वाणीं वन्दे सरस्वतीं वीणायुक्तकण्ठा च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणी वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीषु नित्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्ताम्बां लयलास्यसुवाचिकां कवितुल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पसनासन्नां श्वेतमुच्चिमताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमसङ्गविकासिनीं हिमश्वेतासरां गङ्गां
वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुकावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्स्तां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मी वन्दे सरस्वतीं स्वरस्वत्यै प्रणमस्तोत्रं सरस्वत्या कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च ग्रीवाण्यै सुमङ्गलम् इति श्री सरस्वती स्तोत्रं सम्पूर्णम्।